Jai Sri Krishna. This video is for Gita Olympiad 2025. I am now reciting Bhagavad Gita Adhyaya 15. Om Sri Paramatmane Namaha. Srimad Bhagavad Gita Adha Panchadashodhyayah. श्रीभगवानुवाच ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तौ वेद स वेदवित् अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवाळा अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येह ततोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन चित्वा ततः पदं तत्परिमार्गतव्यै यस्मिन् गता न निवर्तन्ति भूयाः तदेव चाहं पुरुषं प्रपद्ये यतः प्रवृत्तिर्प्रस्ता पुराणे निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामा द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैः गच्छन्त्यमूढा पदमव्ययं तत् न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम ममैवांशो जीवलोके जीवभूतः सनातनः मनःषष्ट्यानीन्द्रियाणि प्रकृतिस्थानि कर्षति शरीरय्यतमाप्नोति यच्छाप्युत्क्रामतीश्वरः गृहीतैत्वानि संयाति वायुर्गन्धानि वाशयत् श्रोत्रैश्चक्षुस्पर्शनैश्च रसनौघ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते उत्क्रामन्तं स्थितं व्यापि बुज्जानं या गुणात्मकं विमूढानानुपश्यन्ते पश्यन्ते ज्ञानचक्षुषः यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्व्यवस्थितं यतन्तोऽप्यकृतात्मनो नैनं पश्यन्त्यचेतसः यथादित्यगतं तेजो जगद्भासयतेऽखिलं यच्छन्द्रमपि यच्छाग्नो तद्देवो विद्धि मामकं गामा विश्वच भूतानि धारयाम्यहमोजसा पुष्णामि चौषधिः सर्वे सोमो भूत्वा रसात्मकः अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानगतः समायुक्तः पचाम्यन्नै चतुर्विधं सर्वश्च चाहं हृदि सन्निविष्टो मतस्मृतिर्ज्ञानमपोहनं च वेदिश्च सर्वे रहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम् द्वाविमौ पुरुषौ लोके क्षरक्षाक्षर एव च क्षरः सर्वाणि भूतानि कूटस्थोऽक्षरमुच्यते उत्तमौ पुरुषस्त्वन्यं परमात्मेयो हृदावृतं यो लोकत्रयमाविश्यं बिभर्त्येवयमीश्वरः यस्माच्चक्षरमतीतोऽहम् अक्षरादपि चोत्तमः अधोऽस्मि लोको वेदेश्च प्रतितं पुरुषोत्तमः एमामेवमसम्मूढो जानाति पुरुषोत्तमं
स सर्वविद्भजति मां सर्वभावेन भारत इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। ओं तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम पञ्चदशोऽध्यायः। ओं श्रीकृष्णार्पणमस्तु।